अथ दुर्गास्तोत्रम्। विराटनगरं रम्यं गच्छमानो युधिष्ठिरः अस्तुवन्मनसा देवीं दुर्गां त्रिभुवनेश्वरीं यशोदागर्भसम्भूतां नारायणवरप्रियां नन्दगोपकुले जातां माङ्गल्यां कुलवर्धनीं कंसविद्रावणकरीम् असुराणां क्षयङ्करीं शिलातले विनिक्षिप्तां माकाशं प्रतिकामिनी वसुदेवस्य भगिनीं दिव्यमाला विभूषितां दिव्याम्बरधरां देवीं खड्गखेटकधारिणीं भारावतरणे पुण्ये ये स्मरन्ति सदाशिवां तान् वै तारयते पापात् पङ्के गामिव दुर्बलाम्। स्तोतुं प्रचक्रमे भूयो विविधैः स्तोत्रसम्भवैः आमत्यन्ति दर्शनाकाङ्क्षी राजा देवीं सहानुजः। राजोवाच नमोऽस्तु वरदे कृष्णे कुमारी ब्रह्मचारिणी बालार्कसदृशाकारे पूर्णचन्द्रनिभानने चतुर्भुजे तनुमध्ये पीनश्रोणीपयोधरे मयूरपिच्छवलये केयूराङ्गदभूषणे भासि देवी यथा पद्मा नारायणपरिग्रहा। स्वरूपं ब्रह्मचर्यं च विशदं तव खेचरी कृष्णच्च विमसा कृष्णा सङ्कर्षणसमाननां बिभ्रती विपुलौ बाहो शक्रध्वजसमुच्छरौ। पात्रं च पङ्कजं घण्टां विशुद्धां चैव या भुवि पाशां धनुर्महाचक्रं विविधान्यायायुधानि च कुण्डलाभ्यां सुपूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे मुकुटेन विचित्रेण केशबद्धेन शोभिना भुजङ्गभोगवासेन श्रोणीसूत्रेण राजता विभ्राजसे छाबद्धेन भोगेनेवहमन्दरः ध्वजेन शिखिपिच्छानमुच्छरितेन विराजसे कौमारं व्रतमास्थाय त्रिदिवं पावितं त्वया तेन त्वं स्तूयसे देवी त्रिदशैः पूज्यसोऽपि च त्रैलोक्यरक्षणार्थाय महिषासुरनाशिनी प्रसन्ना मे सुरश्रेष्ठे दयां कुरु शिवा भव। जया त्वं विजया चैव सङ्ग्रामे च जयप्रदा मामपि विजयं देहि वरदा त्वं च सम्प्रदा। विन्ध्ये चैव नगश्रेष्ठे तव स्थानं च शाश्वतं काळि काळी महाकाळी सीतु मां शुभप्रिये। कृतानुयात्राभूतस्त्वं वरदा कामरूपिणी भारावतारे च ये त्वां संस्मरिक्षयन्ति मानवाः प्रणमन्ति च ये त्वां हि प्रभाते तु नरा भुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतोऽपि वा। दुर्गा तारयसे दुर्गे तत्त्वं दुर्गा स्मृता बुधैः। कान्तारेष्ववसन्नानां मग्नानां च महार्णवे दयूभिर्वा निरुद्धानां त्वं गतिः परमा नृणां। जलप्रतरणे चैव कान्तारेष्वटुवीक्षुष ये स्मरन्ति महादेवी न च सिद्धि ते नरः। त्वं कीर्तिः श्रीर्धृतिः सिद्धिर्ह्रीर्विद्या स्मरन्ति तिह। सन्ध्या रात्रिः प्रभा निद्रा ज्योत्स्ना कान्तिः क्षमादया नृणां च बन्धनं मोहं पुत्रनाशनं धनक्षयं व्याधिं मृत्युभयं चैव पूजिता नाशयिष्यसि। सोऽहं राज्यात् परिभ्रष्टः शरणं त्वां प्रपन्नवान्। प्रणदर्श तथा मूर्ध्ना तव देवि सुरेश्वरे त्राहि मां पद्मपत्राक्षी सत्या सत्या भवस्वनः। शरणं भव मे दुर्गे शरण्ये भक्तवत्सले। एवं स्तुता हि सा देवी दर्शयामास पाण्डवम्। देव्यौ उवाच शृणु राजन्महाबाहो मदीयं वचनं प्रभो। भविष्यत्प्रियचिरातेव सङ्ग्रामे विजयस्थव। मम प्रसादान्निर्जित्य हत्वा कौरवाहिरीं राज्यं निष्कण्टकं कृत्वा भोक्ष्यसे मेदिनीं पुनः। भ्रातृभिः सहितो राजन् प्रीतिं प्राप्स्यसि पुष्कलां। मत्प्रसादश्च ते सौख्यं मारोग्यं च भविष्यति। ये नराः कीर्तियष्यन्ति लोके विगतकल्मषः। तेषां तुष्टा प्रदास्यामि राज्यमायुर्वपुः सुतं। प्रवासे नगरे वापि सङ्ग्रामे शत्रुसङ्कटे अटव्यां दुर्गकान्तारे सागरे गहने किरौ। ये स्मरन्त्यशि मां राजन् यथाहं भवता स्मृता। न तेषां दुर्लभं किञ्चित् स्मिष्टलोके भविष्यति। इदं स्तोत्रवरं भक्त्या शृणुयाद्वा पठेत वा। तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डव। मत्प्रभावाच्च वः सर्वान् विराटनगरे स्थितान्। न प्रकञ्जायन्ति कुरवो नरा वा तन्निवासिनः। इत्युक्ता वरदा देवी युधिष्ठिरमर्दयम्। रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयत। इति श्री दुर्गास्तोत्रं सम्पूर्णम्।